अस्य प्रपञ्चस्य उत्पत्तेः कारणं जगज्जननी महादेवी। तस्याः अनुग्रहेण भूमातुः आविर्भावः। भूमिदेव्याः अनुग्रहेण भारतमातुरुत्पत्तिः। ततः अस्य जन्मनः कारणभूता अस्माकं जननी। एवं चेत् सर्वत्र मातुः कृपा एव दृश्यते। मान्यते पूज्यते या सा माता इति। मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव इत्येतेषु वैदिकवाक्येषु मातृसम्बन्धवाक्यमेव प्रथमं दृश्यते। नास्ति मातृसमं देवं, नास्ति पितृसमो गुरुः, तयोः प्रत्युपकारोऽपि न कथञ्चन विद्यते। अतः मातृऋणं प्रत्यर्पणं केनापि अशक्यम्। तर्हि किं कर्तुं शक्नुमः? तयोर्नित्यं प्रियं कुर्यात् कर्मणा मनसापि वा, एवं बोधयति कूर्मपुराणम्। दूरस्थानां सन्ततीनामपि मनोव्यथां ज्ञातुं माता एव शक्नोति, न तु पिता। मातृत्वभावः प्रकृतेः भावः। अयं भावः समस्तजन्तुषु वर्तते अपि। सुषुप्तौ अपि सन्ततीनां चलनं सा अनुभवति। नवजातशिशोः वेदना, बुभुक्षा, निद्रा एवं प्रकारेण सकलमपि जननी एव ज्ञातुं शक्नोति। मातृदेहात् गर्भावस्थायां या नाडी बन्धिता आसीत्, सा नाडी आजीवनं जनन्या अदृश्यरूपेण रक्षिता इव दृश्यते। आस्तां तावदीयं प्रसूतिसमये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च सांवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्याक्षमो दातुं निष्कृतिमुन्नतोऽपि तनयः तस्यै जनन्यै नमः। धन्यवादाः।